भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत इखवे नमः बाहुभ्यां मुतते नमः जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकषेः यामेघं गिरिशन्तहस्ते बिभर्घस्तवे शिवाङ्गिरित्रतां कुरु माहिघोषेः पुरुखं जगद शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमि जगद यक्ष्मद्भुं सोमना असत अद्य वोचदधिवक्ता प्रथमो दैव्यो भिखक अहेष्ट सर्वान् जम्भयन् सर्वाश्च जातो धान्यो धराचेः परासुव असौ जस्ताम्रो अरुण उत बभ्रोः सोमङ्गलः ये चैलघो रुद्रः अभितो दिक्षु श्रिताः सहस्रशो वैखा गुहेड इमहे असौ जो सर्पति नीलग्रीव विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नोदहार्जः सदृष्टो मृडयातेन नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अथो जे अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रपञ्च धन्वनस्त्वमुभयो राज्ञोर्जाम जाश्च ते हस्त इखवः पराता भगवो वप विद्यन्धनो कपर्दिनो वैशल्यो माणवा उत अनेशन्नस्य जा इखव आभोरस्य नेखं गधिः जातेः त्रिम्मे दुष्टमहस्ते बभूवते धनुः तयास्मन् विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतेरस्मान् ऋणक्तो विश्वतः अथो ज एकोधिस्तवारे अस्मन्निधेहितम् अवतत्यधनुष्वद्भुं सहस्राक्षसते खुदे निषेज्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायान तदाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधेः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररेणिकः मानस्तोके तनये मान आयुके मानो गोकुमानो अश्वेखुरेरिकः मानो वीरान् रुद्रभामिनो बधीरे हविक्मन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शकपिञ्जराय त्विघेमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुषाय व्याधिनिर्नानां
सूताय अन्त्यैवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमः नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निर्व्याधिन अव्याधिनीनां पतये नमो नमो निखङ्गिणे खगुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमः नमो वञ्चते परिवञ्चते स्थायोनां पतये नमो नमो निखङ्गिण एकोधिमते तस्कराणां पतये नमो नमः श्रीकायेभ्यो जिगाघोषद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चारद्भ्यो विकृन्तानां पतये नमः नमः उष्णीक्षिणे गिरिचराय कुलञ्चानां पतये नमो नमः एकोमद्भ्यो धन्वायेभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो सद्भ्यश्च वो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्यः आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नमः आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः ओगणाभ्यस्त्रिभुवनेभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथेभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्गृहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वनेभ्यो मृगयोभ्यश्च वो नमः नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो